सर्वेभ्यो नमो नमः। शुभ सायं। नमो नमः। नमो नमः। नमो नमः। नमो नमः गुरुमान्। नमो नमः। नमो नमः। अस्तु, नमो नमः। सङ्कल्पपाठं का करोति? सङ्कल्पपाठम् अहं अस्तु, अनिता अस्तु, भवतु, करोतु। अंकिता अस्ति, अस्तु, करोतु। संकल्प मंत्र। पठामि संस्कृत नित्यं, वदामि संस्कृत सदा, ध्यायामि संस्कृत सम्यक्, वन्दे संस्कृत मातरम्। संस्कृतस्य प्रचाराय नैज सर्वत्यजमह्यं, संस्कृते च सदा भक्ति, वन्दे संस्कृत मातरम्। संस्कृतस्य कृते जीव, संस्कृतस्य कृते मन, आत्मनं आहुतं मने वन्दे संस्कृतमातरम्। नमो नमः। धन्यवादः। धन्यवादः। नमो नमः। अस्तु, गतदिवसे वयं किं पठितवन्तः वदन्ति वा? कुतः गतदिवसे बहिः वयं किं पठितवन्तः? कुतः अत्र इतः बहिः अन्तः। शोभनं, धन्यवादः। तो इदानीं वयं भिन्नः विषयः यः वर्तते तं विषयं वयं पठामः। तत्र वस्तुतः एकनिमिषम्। क्रियापदानां बहुवचनरूपाणि वयं पश्यामः। क्रियापदानि वयं पठितवन्तः। म्यूट् करोतु दमयन्ति। हाँ, तो क्रियापदानां विषये वयं पूर्वं पठितवन्तः। यथा बालकः गच्छति, अर्णवः पठति, समर्थः लिखति, एवमेवं कृत्वा क्रियापदानां प्रयोगं वयं पूर्वं पठितवन्तः। अधुना तेषां किं भवति, बहुवचनरूपाणि कथं भवति तद्वयं पठामः। अस्तु, इदानीं पटलं पश्यामः, चर्चां च कुर्मः, व्यवहारे वयम् आनयामः। अस्तु, पटलं दृश्यते वा? आं महोदय। हाँ। आं महोदय। अस्तु, तो अत्र पश्यन्तु किमस्ति, गच्छति। गच्छति इति वयं पूर्वं पठितवन्तः क्रियापदानां प्रयोगः। गच्छति, आगच्छति, पठति, लिखति, एवं प्रकारेण। तो एतेषां बहुवचनरूपाणि पश्यन्तु। यथा गच्छति, गच्छन्ति, आगच्छति, आगच्छन्ति, पठति, पठन्ति, लिखति, लिखन्ति, खादति, खादन्ति, पिबति, पिबन्ति, हसति, हसन्ति। पुनश्च अत्र पश्यन्तु, क्रीडति, क्रीडन्ति, पश्यति, पश्यन्ति, वदति, वदन्ति, धावति, धावन्ति, करोति, कुर्वन्ति, उत्तिष्ठति, उत्तिष्ठन्ति, उपविशति, उपविशन्ति, एवं प्रकारेण भवति। अर्थात् गच्छति यदि वदामः, कश्चनः एकः गच्छति अथवा एका गच्छति। बहुवचने अस्ति तर्हि बहुजनाः गच्छन्ति इति भवति। तो अत्र एकवारं भवन्तः दृष्ट्वा पठन्तु। एतावत् पर्यन्तं हसन्ति पर्यन्तं पठन्तु। सर्वे पठन्तु। गच्छति, गच्छन्ति, गच्छति, गच्छति, आगच्छति, पठति, पठति, पठन्ति, लिखति, खादति, खादन्ति, पिबन्ति, पिबन्ति, सुन्दरम्। अत्र पश्यन्तु, क्रीडति, क्रीडन्ति, वदन्तु।
क्रीडति क्रीडन्ति पश्यति पतति धावन्ति भाति वसति गच्छति गच्छन्ति उपविशति आगच्छन्ति। सुन्दरम्। अत्र पश्यन्तु इदानीं वाक्यरचना अस्ति। छात्रः गच्छति अर्थात एक छात्र जाता है। छात्रः गच्छति ओडिया मध्ये किं वदति? छात्रटी जाउछि छात्रटी जाउछि। अस्तु। पुनश्च छात्राः गच्छन्ति बहु छात्राः। अत्र किमस्ति? बहवः छात्राः बहुवचने प्रयोगः जातः। बहुवचने अस्ति। छात्राः गच्छन्ति। के गच्छन्ति? छात्राः गच्छन्ति। अत्र प्रश्नः भवति कः गच्छति? कौन जाता है? पुनश्च अत्र छात्राः गच्छन्ति तो किं भवति? के गच्छन्ति? कौन कौन अर्थात कौन लोग, कौन छात्र अथवा कौन लोग जा रहे हैं? कौन जा रहे हैं बहुवचने। शिष्यः आगच्छति। शिष्यः आगच्छति। शिष्य आ रहा है अथवा आता है। शिष्याः आगच्छन्ति। आगच्छन्ति एवं भवति। पुनश्च बालिका पठति। बालिकाः पठन्ति बहुवचने। बालकः लिखति। बालकाः लिखन्ति। अत्र भवति शुकः खादति। शुकाः खादन्ति। हंसः पिबति। हंसाः पिबन्ति। नायकः हसति। नायकाः हसन्ति। एवं प्रकारेण वाक्यरचना करणीया। अधुना भवन्तः एकवारं पठन्तु। हसन्ति। हसन्ति। सुन्दरं, धन्यवादः। अधुना द्वयं वाक्यं लिखित्वा स्थापयन्तु। अनन्तरम् अन्यानि वाक्यानि लेखिष्यन्ति। अभी केवल 2 वाक्य आप लोग अपने अपने कॉपी पर लिख लो। उसके बाद बाकी वाक्य जब मैं कक्षा के बाद दे दूंगी तब लिख लेना, ठीक है? अभी केवल 2 वाक्य लिखो। छात्रः गच्छति। छात्राः गच्छन्ति। शिष्यः आगच्छति। शिष्याः आगच्छन्ति। ये 2 वाक्य लिख लो। 2 अर्थात 4 होगा। आं महोदय। अभवत्? अस्तु। तो इदानीम् अहं
वदामि एकमेकं कृत्वा पृच्छामि भवन्तः उत्तरं ददतु इति भवति। अस्तु अहं पृच्छामि अत्र एषा अस्ति अहम् एकशः पृच्छामि। हा दीपक वदतु एकम् उदाहरणं ददातु। आं महोदय। हम्म, बालकः गच्छति, हम्म, बालकाः गच्छन्ति। सुन्दरं। हा सुस्मिता वदतु। सुमित्रा सुमित्रा छात्रः गच्छति छात्राः गच्छन्ति। सुन्दरं। रश्मि वदतु। नमो नमः गुरुमा। नमो नमः। बालकः लिखति बालकाः लिखन्ति। सुन्दरं। सागरिका वदतु। आं महोदय। बालकः गच्छति बालकाः गच्छन्ति। सुन्दरं। जन्मेजय वदतु। जन्मेजय अस्तु इति वदतु। शुकः खादति शुकाः खादन्ति। अस्तु तृप्तिमयी वदतु। छात्रः भ्रमति छात्राः भ्रमन्ति। उत्तमं। वनिता रामः गच्छति सीताः गच्छन्ति। रामः गच्छति सीताः गच्छन्ति। हा एताः गच्छन्ति। अस्तु शोभनं। हा सुस्मिता वदतु। आं महोदय। शिष्यः हम्म, पिबति शिष्याः पिबन्ति। सुन्दरं। दमयन्ति। हंस पिबति हंस गच्छति। किं किं हंस पिबति हंस हम्म, गच्छति। हंसः न बहुवचने हंसाः पिबन्ति एवं वदतु। हा वदतु आज्ञा। पुनः वदतु। हंसः पिबति हंसः गच्छन्ति। हाँ हंसाः साः इति वदतु। आदि मात्रा लगाओ। हंसाः वदतु। सा हंसा पिबति हंसा गच्छन्ति। अस्तु भवतु। जब क्रियापद लो तो एक साथ मतलब एक जैसा ही क्रियापद ले लो ताकि आप लोगों को भी समस्या ना हो समझने में। ठीक है क्योंकि हसती ठीक का है। हम लोग गच्छति का हम लोग बहुवचन कर लेंगे ना। जो क्रियापद एक वचन में दे रहे हो उसी का बहुवचन आप कर पा रहे कि नहीं वो देखना है ना। तो इसलिए एक ही क्रियापद लेना है अलग अलग नहीं लेना है। ठीक है अस्तु। ज्योतिर्मयी वदतु। बालिका पश्यति बालिकाः पश्यन्ति। हाँ हरप्रिया। आं महोदय। हाँ शिष्यः आगच्छति शिष्याः आगच्छन्ति। शिष्याः आगच्छन्ति छन्ति एवं वदतु। शिष्यः आगच्छति शिष्याः आगच्छन्ति। शिष्याः आगच्छन्ति। अस्तु अनिमा वदतु। आं महोदय। हम्म, छात्रः गच्छति छात्राः गच्छन्ति। रश्मिता। बालकः खादति बालकाः खादन्ति। सिन्धराणि। पुत्रः पठति पुत्राः पठन्ति। अस्तु शोभनं। दीपाञ्जलि। आं महोदय। नमो नमः गुरुमा। नमो नमः नमो नमः। सिंहः खादति सिंहाः खादन्ति। सिंहाः खादन्ति परन्तु सिंहा घा उच्चारण नास्ति हा सिंहाः सिंहः सिंहाः इति। हा सिंहाः। अस्तु दीप्ति वदतु। दीप्तिरानी। ओम महोदय। बालिकाः गच्छति बालिकाः गच्छन्ति। बालिकाः इति एकवचने नास्ति
बालिका एकवचने केवलं बालिका इति। बालिका गच्छति बालिकाः गच्छन्ति इति। अस्तु। हा दीप्ति रेखा वदतु। आं महोदय हम्म, बालक खादति बालकाः खादन्ति। सुन्दरम्। अनन्या वदतु। आं महोदय बालिका पठन्ति बालिकाः पठन्ति। बालिका पठति पठति वदतु। बालिका पठति बालिकाः पठन्ति। बालिका पठति बालिकाः पठन्ति। सुन्दरम्। पुनश्च प्रलिप्ता। छात्रः क्रीडति छात्राः क्रीडन्ति। अर्पिता। सीता हसति सीताः हसन्ति। रूबी। शशकः भ्रमति शशकाः भ्रमन्ति। शुभलक्ष्मी। शुकः खादति शुकाः खादन्ति। अंकिता। आं महोदय छात्रः आगच्छति छात्राः आगच्छन्ति। आगच्छन्ति आगच्छन्ति वदतु। छात्राः आगच्छन्ति छात्राः आगच्छन्ति। न छात्रः आगच्छति वदतु। छात्रः आगच्छति। आम् छात्रः आगच्छति बहुवचने भवति छात्राः आगच्छन्ति। पुनश्च ममता अस्ति। ममता। नमो नमः महोदय। नमो नमः। बालकाः धावति बालकः धावति बालकाः धावन्ति। सुन्दरं। धावन्ति वदतु। धावन्ति। धावन्ति बालकाः धावन्ति। सुन्दरं। श्रावणी वदतु। बालिकाः पठति बालिकाः पठन्ति। बालिकाः एकवचने काः इति नास्ति विसर्ग नास्ति अतः बालिका केवलं सरलतया वक्तव्यं बालिका। बालिका इति वक्तव्यम्। अस्तु वदतु पुनरेकवारं वदतु। बालिकाः पठति बालिकाः पठन्ति। न बालिकाः पठति नहीं होता बेटा। एक वचन में बालिका बोलो। बालिका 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 उसमें विसर्ग मत लगाया करो। उच्चारण में हा मत लाया करो। ठीक है। बालिका हा ऐसा मत बोलो। ठीक है। वो बहु हाँ केवलम किम वक्तव्यम बालिका। बालिका। सुंदरम। श्रावणी अभवत ना। श्रावणी अभवत। श्रावणी आपने बोला ना अभी। आज्ञा। अस्तु तो इदानीम् अस्ति समल। आं महोदय बालकः पठन्ति बालकाः पठन्ति। बालकः पठन्ति नहीं होता है बेटा। पठति पठति एक वचन में पठति। पठन्ति बालकः पठति बालिकाः पठन्ति। हाँ बालकः पठति बालकाः पठन्ति एवं। राजलक्ष्मी। बालकः गच्छति बालकाः गच्छन्ति। सुन्दरं। सुरेश। आं महोदय नमो नमः। नमो नमः। राम लिखति रामः लिखन्ति। सुन्दरम्। अच्छा तुलसी वदतु। आं महोदय नमो नमः। अश्वः धावति अश्वाः धावन्ति। सुन्दरं। संगीता। युवकः गच्छति युवकाः गच्छन्ति। गच्छन्ति युवकाः गच्छन्ति। अस्तु पुनः हाँ सुनि वदतु।
छात्रः गच्छति छात्राः गच्छन्ति। छात्राः गच्छन्ति। अस्तु, इतोपि कोऽपि वदति वा? इतोपि सत्यराम वदतु। सत्यराम वदतु। नमो नमः महोदय। नमो नमः। रामः पठति रामः पठन्ति। रामाः पठन्ति, बहुवचने रामाः पठन्ति इति। पुनः वदतु एकवारम्। रामः पठति रामः पठन्ति। रामाः पठन्ति। रामाः वस्तुतः किसी का अगर जो नाम लो तो उसका बहुवचन करके आप जो है ना बहुवचन का रूप कर लोगे ना, तो फिर जो देखो राम पढ़ता है और राम लोग, मतलब बहुवचन उसको कैसे करोगे? राम मतलब क्या है? राम का मतलब है जो एक किसी एक के पुरुष का नाम लिया जा रहा है ना? और उसको बहुवचन कैसे करोगे? जैसे सत्यराम, एक सत्यराम पढ़ रहा है और बहुत सत्यराम पढ़ रहा है, तो सत्यराम बहुत भी होना चाहिए, एक साथ 2-3 होना चाहिए ना, है कि नहीं? हाँ, अगर पास ना रहे 2-3 तो फिर जो उसको बहुवचन कैसे करोगे, है ना? तो इसलिए कोई मतलब बालक या कोई जातिवाचक ले लेना है, जातिवाचक विशेषण पद ले लेना है ना? नामवाचक के विशेषण पद नहीं लेना है। समझ में आया? जैसे कोई मनुष्य बोल सकते हो, अश्व, गज, है ना, अज, शिक्षकः, छात्रः, ये सब क्या हो रहा है? जाति, जो एक समूह को दर्शाया जाता है, समझाया जाता है। अस्तु, के साहु? आं महोदय। नमो नमः। बालकः गच्छति बालकाः गच्छन्ति। सुन्दरं, धन्यवादः। अस्तु, तो इदानीं वयं किं पश्यामः? इदानीं में भिन्नतया किञ्चित् वयम् अभ्यासं कुर्मः। बाकी सब हाथ को नीचे कर दो, हाथ नीचे कर दो, हाथ उठाया हुआ है। तो अभी देखते हैं कुछ, जैसे कि हम लोगों ने पढ़ा अब दूसरों के लिए, यहाँ तक हम लोगों ने दूसरों के लिए, जैसे बालक जाता है, बालक पढ़ता है, बालक लिखता है, ये सब दूसरों के लिए हो रहा है। तो अपने लिए क्या होगा? ठीक है, अपने लिए जैसे कि अहम, अहम ये जो हो रहा है उसका बहुवचन वयम, हम सब। अहम का अर्थ है मैं और वयम का अर्थ है हम सब। तो अहम जो होता है उसके साथ क्या लगाना पड़ेगा क्रियापद, वो भी देखना है। तो अत्र पश्यन्तु, यथा अहम वदामि, अहम वदामि, अहम वदामि, वयं वदामः, वयं वदामः, अहम वदामि, वयं वदामः इति भवति। स्पष्टं? वयं वदामः। अहं खादामि, अहं खादामि, वयं खादामः, वयं खादामः। अहं हसामि, अहं हसामि, वयं हसामः, वयं, वयं हम सब, है ना? अहम का अर्थ है मैं खाती हूँ अथवा खाता हूँ, अहम खादामि, अहम खादामि। वयं खादामः, हम सब खाते हैं। अहम पठामि, अहम पठामि, वयं पठामः, वयं पठामः। अहम लिखामि, अहम लिखामि, वयं लिखामः, वयम। अहम का अर्थ है मैं और वयम का अर्थ है हम सब। ठीक है, समझ में आया अभी? आम गुरुमा। अत्र अभ्यासं कुर्मः किञ्चित्, तदा इतोपि स्पष्टं भविष्यति। अत्र पश्यन्तु,
अत्र अहं यदि भवति तर्हि तस्य बहुवचनप्रयोगः कथं भवति तदपि पूर्वं मे लिखितं वर्तते। अस्तु, अत्र केवलम् अभ्यासं कुर्मः चेत् इदानीं सम्यक्तया इतोपि स्पष्टं भवितुं शक्यते। अभ्यासं कुर्मः चेत् तदा एव भविष्यति। अस्तु, भवतु नाम पटलं दृश्यते वा? आम् महोदय। अहं अहं वदामि, अहं वदामि। बहुवचने भवति वयं वदामः, वयं वदामः। वदामः। पुनश्च अहं पठामि, पठामि। किं भवति? वयं वयं पठामः। पठामः। अहं लिखामि, वयं लिखामः। वयं लिखामः। वयं लिखामः। सुन्दरम्। अहं स्मरामि, वयं स्मरामः। स्मरामः। अहं भजामि, भजामि अर्थात भजन करता हूँ अथवा करती हूँ। अहं भजामि, वयं भजामः। वयं भजामः। वयं भजामः। अहं पश्यामि, वयं पश्यामः। वयं पश्यामः, वयं पश्यामः। अहं क्रीडामि, क्रीडामि। तर्हि वयं क्रीडामः। वयं क्रीडामः। अस्तु, तो एतद् भवन्तः पश्यन्तु। अहं वयं तत्र किं भवति? अहं वयम् इत्यस्य तत्र बहुवचने क्रियापदानां बहुवचनरूपाणि। अत्र बिन्दु भवति अद्यतनीयपाठः यः वर्तते तस्य किं नाम अस्ति? तस्य नाम भवति क्रियापदानां बहुवचनरूपाणि, बहुवचनरूपाणि इति एवमस्ति। अस्तु, तो इदानीं भवन्तः एकवारं पठन्तु, सर्वे पठन्तु, सर्वे एतत् पठन्तु। अहं वदामि, वयं क्रीडामि, वयं क्रीडामः। धन्यवादः। अस्तु, तो लिखित्वा स्थापयन्तु एकवारं, ततः परं मे उदाहरणानि वयं वदामः। म्यूट कुर्वन्तु।
नहीं, आवाज नहीं आ रही है। नहीं, हम तो कुछ बोल भी नहीं रहे हैं, हमने लिखने के लिए बोला है। ये जो लिखा हुआ है ना, ये सब आप लोग लिखिए, अपने अपने कॉपी पर लिख लो। आम महोदय। आम महोदय। अभवत वा? आम। ओके। आम आम महोदय। महोदय अभवत। जब अगर कुछ हो जाए तो उसके बाद अभवत बोलना पड़ेगा, ठीक है? अभवत, हो गया। अभवत का अर्थ है हो गया, अभवत। सर्वेषाम अभवत वा? सबका हो गया? अभवत्। इदानीं वयं प्रयासं कुर्मः एकमेकं वाक्यं वक्तुम्। एक एक वाक्य आप सब बोलोगे। कौन कौन बोलना चाहेगा? अच्छा, राजलक्ष्मी वदतु। अहं पठामि, वयं पठामः। अर्पिता? अहं गच्छामि, वयं गच्छामः। अंकिता? अहं लेखामि, अहं लेखामः। अहं लिखामि, वयं लिखामः। वयं। ओडिया में क्या बोलोगे? ओडिया में क्या बोलोगे? बोलो। अहम को क्या बोलोगे? मुंह, है ना? मुंह। और उसका बहुवचन क्या होगा? आंबे माने। आंबे माने। हाँ, आंबे माने। तो इसका क्या होता है? हम लोग भी आंबे माने ऐसे नहीं बोलते हैं, हम लोग आमी बोलते हैं, ठीक है? अच्छा, तो अधुना पश्यन्तु, तत्र अहं लिखामि, वयं लिखामः, ऐसे होगा, ठीक है? पुनः वदतु, शुद्धरीत्या वदतु। अहं लिखामि, वयं लिखामः। वयं लिखामः। अस्तु, पुनश्च अस्ति अंकिता अभवत् न? अंकिता? आं महोदय। अस्तु, रश्मि? अहं स्मरामि, वयं स्मरामः। सुमित्रा? आं महोदय। अहं पश्यामः, वयं पश्यामः। नहीं बेटा, अहम पश्यामि। आपने नहीं लिखा क्या कॉपी पर? आपने लिखा है क्या? हाँ जी। हाँ, अगर लिखा है तो गलत क्यों हो गया? अहम लिखामः नहीं होता है, अहम लिखामि। आं महोदय। अहं पश्यामि, वयं पश्यामः। हाँ, वयं पश्यामः। अहम पश्यामि, वयं पश्यामः। अस्तु, संध्याराणी? अहं भजामि, अहं भजामः। अहम का बहुवचन करो। वयं भजामः। हाँ, वयं भजामः। अच्छे से ध्यान से देखो, ध्यान से देखकर ही बोला करो, ठीक है? इति। अहं गायामि, वयं गायामः। समल? अस्तु, ध्वनिः न आयाति सम्यक्तया। अस्तु, भवतु नाम। ममता वदतु। अहं गच्छामि, वयं गच्छामः। दीपक वदतु। अहं नयामि, वयं नयामः।
तृप्तिमयी अहं लिखामि वयं लिखामः वनिता वनिता अहं क्रीडामि वयं क्रीडामः आं महोदय अहं क्रीडामि वयं क्रीडामः आम् सागरिका वदतु आं महोदय सागरिका अहं पठामि वयं पठामः दीप्ति अहं पठामि वयं आम् पठामः दीप्ति रेखा आं महोदय अहं भजामि वयं दीपांजलि भजामः आं महोदय अहं दृश्यामि वयं पश्यामि दृश्यामः दृश्यामि नहीं होता है बेटा पश्यामि अहं पश्यामि वयं पश्यामः पुनः वदतु अहं पश्यामि वयं पश्यामः अस्तु ज्योतिर्मयी वदति वा आं महोदय अहं धावामि वयं धावामः रश्मिता अहं खादामि वयं ललिता खादामः अहं पठामि वयं पठामः सुन्दरं जन्मेजय अहं पश्यामि वयं पश्यामः आम् अंकिता अंकिता हरप्रिया अहं हसामि वयं हसामः शुभलक्ष्मी अहं क्रीडामि वयं क्रीडामः क्रीडामि क्री इति उच्चारणं भवेत् अस्तु तुलसी अहं स्मरामि वयं स्मरामः रूबी अहं पृच्छामि वयं पृच्छामः पुष्पा अहं पृच्छामि वयं पृच्छामः आमां पुष्पा अहं वदामि वयं वदामः दीप्ति अहं लेखामि वयं लेखामः लिखामः वयं लिखामः अस्तु सुरेश अहं पिबामि वयं पिबामः शिवप्रसाद अहं लिखामि वयं लिखामः आम रेखा नमो नमः गुरुवर नमो नमः अहं पठामि वयं पठामः रश्मिता आं महोदय अहं दृश्यामि वयं दृश्यामः सुस्मिता दिशामि न भवति अहं भजामि वयं भजामः रुको ये रश्मिता ने क्या बोला रश्मिता पुनः वदतु रश्मिता हरिओम रश्मिता रश्मिता मैं बोल देती हूँ दृश्यामी नहीं होगा ठीक है दृश्यामी को पश्यामी बोला जाता है दृश्यामी नहीं होता है ठीक है आम महोदय हाँ अभी आम महोदय बोल रहे हो पहले जब मैंने नाम बोला हाँ? अच्छा तो दृश्यामी नहीं होगा ध्यान पश्यामि पश्यामि अहं पुनः वदतु अहं पश्यामि वयं अहं पश्यामि वयं पश्यामः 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 पुनः तस्मै हाँ सुस्मिता अभवत् अनिमा वदतु आं महोदय अहं स्मरामि वयं स्मरामः सत्यराम अहं क्रीडामि वयं क्रीडामः अस्तु दिव्यरञ्जना अहं क्रीडामि वयं क्रीडामः
कीर्तिरंजन, कीर्तिरंजन। हाँ महोदय। बालकः कितना अहम किरति वयम किरति। अभी तक आपने नहीं लिखा शायद, जो मैंने लिखने को दिया था आपने नहीं लिखा। आपने लिखा क्या? नहीं लिखा ना? हाँ महोदय। क्यों नहीं लिखा? इसीलिए तो गड़बड़ है। और कहाँ गए थे आप जब मैं अहम और वयम पढ़ा रही थी? आप कहाँ थे? बोलो बेटा, आप कहाँ थे? आपने नहीं सुना ध्यान से? आपने ध्यान से नहीं सुना? अहम मैं अभी पढ़ाई हूँ, जो भी पढ़ाया गया है अभी, अहम और वयम। अहम मैं, वयम हम सब। तो अहम के साथ ती नहीं लगेगा क्रियापद में, मी लगेगा। जैसे अहम वदामि मैं बोलती हूँ, अथवा पुरुष होने से बोलता हूँ। अहम वदामि वयम वदामः हम सब बोलते हैं। वयम वदामः इति भवति। स्पष्टमस्ति? अहम वदामि वयम वदामः इति एव भवति। अधुना वदतु, एकम् उदाहरणं ददातु। आपको समझ में नहीं आया? हाँ, शिव प्रसाद वदतु। आं महोदय। के साहु? अहम पश्यामि वयम पश्यामः। अस्तु। रेखा? आं महोदय। अहं लिखामि वयं लिखामः। अस्तु, शोभनम्। तो एक प्रकारेण वयं पठितवन्तः अहं वयम् इति वयं सर्वेपि पठितवन्तः। तत्र समस्या अस्ति वा? नास्ति महोदय। भवतु नाम तर्हि। तो इदानीं मे किं भवति, भिन्नः प्रयोगः यद् वर्तते तद् वयं पठामः। भवन्तः सम्यक्तया एकवारं द्रष्टुं शक्नुवन्ति। मम ध्वनिः आयाति वा? आं महोदय। अस्तु अस्तु, भवतु तर्हि। इदानीम् एतत्तु अभवत्। सम्प्रति भिन्नः विषयः अपि वर्तते, एतत् कर्तनं कुर्मः। अपरः विषयः अत्र पश्यन्तु, पटलं दृश्यते? तो अत्र पश्यन्तु, भवान् भवन्तः भवती भवत्यः सः ते एषः एते कः के सा ताः इति बहुवचन प्रयोगं वयं पश्यामः। तो भवान् गच्छति, अत्र किमस्ति? भवान् गच्छति। भवन्तः गच्छन्ति, भवन्तः गच्छन्ति। आप जाते हैं, आप सब जाते हैं। आप जाते हैं, आप सब जाते हैं। भवती गच्छति, भवत्यः गच्छन्ति। आप जाते हैं, आप सब जाते हैं। अर्थात महिला स्त्रीलिंगे भवति, परंतु पुल्लिंगे भवान् इति। सः गच्छति, ते गच्छन्ति। एषः गच्छति,
एते गच्छन्ति। पुनश्च कः गच्छति, कौन जाता है। के गच्छन्ति, कौन लोग जा रहे हैं। एवं अस्ति। सा गच्छति, वह जाती है। ताः गच्छन्ति, वो सब जा रहे हैं। ये स्त्रीलिंग में हो रहा है। एतत् स्त्रीलिंगे एव प्रचलति। तो अधुना तु द्वारा किं कुर्मः। तु अर्थात आदेश निमित्तं गच्छतु, गच्छन्तु, गच्छतु, गच्छन्तु। गच्छतु का अर्थ हो रहा है आप जाइए। भवान गच्छतु, आप जाइए। भवन्तः गच्छन्तु बहुवचन में क्या होगा, आप सब जाइए। इसको बोलने के लिए भवन्तः प्रयोग करना पड़ेगा अगर पुल्लिंग है ना। कई पुरुष अगर हो तो फिर ये भवन्तः बोलेंगे, ठीक है। और महिलाएं है तो भवत्यः, भवत्यः गच्छन्तु, आप सब जाइए। तो तु द्वारा वयम् आदेशं कर्तुं शक्नुमः। तु इत्यस्य प्रयोगेन आदेशः भवति। यथा आदेशाय, आदेशाय सरलतया अत्र वयं पाठयामः। आदेशाय तु इति वयं वक्तुं शक्नुमः। तु यथा गच्छतु, गच्छतु, गच्छतु तत्र किं भवति, गच्छन्तु, गच्छन्तु। पठतु, पठतु, पठतु। तस्य बहुवचने पठन्तु। लिखतु, लिखन्तु। खादतु, खादन्तु। खादन्तु। स्मरतु, स्मरन्तु। स्मरन्तु। नयतु, नयन्तु। भवतु, भवन्तु, भवन्तु। पुनश्च आगच्छतु, आगच्छन्तु। आगच्छन्तु। अस्तु। तो एवं प्रकारेण वयं किं कर्तुं शक्नुमः, बहुवचन प्रयोगं कर्तुं शक्नुमः। बहुवचने एवं रूपाणि भवति। परंतु आदेशाय, जब कभी हम लोग किसी को आदेश करते हैं तो ऐसे बोल सकते हैं, आप जाइए, आप खाइए, आप पढ़िए, आप लिखिए, है ना। आप हंसिए, आप लाइए, तो ये सब होता है। और बहुवचन में आप सब करिए, आप सब लिखिए, आप सब बोलिए, तो ये होता है। हाँ, अधुना एतदेकवारं पठन्तु, सर्वे पठन्तु। ये मैं बोलती हूँ ना, पठन्तु पठन्तु, ये ही होता है। पठन्तु मैं बोलती हूँ ना, पढ़िए, पठन्तु।
गच्छतु गच्छतु पढ़ो एक बार तेरे को गच्छतु लिखतु पठतु स्मरन्तु अयन्तु भवन्तः आगच्छन्तु शोभन धन्यवाद। अधुना लिखित्वा स्थापयन्तु। ये लिख लीजिए, इसको लिख लीजिए। आं महोदय। अभवति न अभवत। पूरा कब लिखा? स्क्रीनशॉट मत लिया करो, लिखो। हर समय शॉर्टकट अच्छा नहीं है। मैं कुछ किसी कारण से ही तो लिखने के लिए बोल रही हूँ। लिखो इसको, पूरा लिखो। स्क्रीनशॉट ले लिया और अभवत बोल दिया। हाँ, देख देख कर अच्छे से लिखो। बाद में लिखूंगी ऐसा मत सोचना, लिखो। अभवत् महोदय। अभवत् गुरुमा। अभवत् गुरुमा। महोदय। अभवत् महोदय। अस्तु। अभवत् महोदय। हाँ हाँ, अभवत् महोदय। अस्तु भवतु। तर्हि आम्, अस्तु भवतु। तो इदानीं वयम् एतावत् पर्यन्तं पठितवन्तः। तत्र नूतनतया हाँ, नूतनतया वयं किम् अस्तु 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 भवतु। तो नूतनतया किं किं पठितवन्तः? नूतनतया पठितवन्तः एकवचनतः बहुवचनं क्रियापदानां बहुवचनरूपाणि। हाँ, एतानि क्रियापदानि सन्ति। एतानि कर्तापदानि न सन्ति, क्रियापदानि सन्ति।
हरि ओम। नमो नमः। नमो नमः। नमो नमः गुरुमा। ध्वनिः अकस्मात् एव तत्र काचित् समस्या जाता, अकस्मात् एव कर्तनम् अभवत्। अस्तु, भवतु नाम। तो अद्य एतावत् पर्यन्तं वयं पठितवन्तः। तत्र आज्ञानिमित्तं मे किं भवति, यदा वयं मे कमपि आदेशं कुर्मः तदा किं भवति, तु इति योजनीयं। तु, गच्छतु, खादतु, पठतु, लिखतु इति तु योजयामः। पुनश्च यदि तत्र भवति बहुवचने तर्हि अन्तु, गच्छन्तु, खादन्तु, लिखन्तु, पठन्तु एवं प्रकारेण भवति। अस्तु, भवतु नाम। तो अद्य अत्रैव समापयामः, पुनरपि श्वः पठिष्यामः। इदानीं मे समयः अपि सञ्जातः। सर्वे सम्यक्तया उपविशन्तु, शान्तिपाठं कुर्मः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेभ्यो नमो नमः। पुनर्मेलिष्यामः। शुभमस्तु, शुभं मङ्गलं, शुभरात्रिः। ओम। नमो नमः गुरुमा। नमो नमः नमो नमः गुरुमा। नमो नमः।